दशकम् 88 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। प्रागेवाचार्यपुत्रा ऋतिनिशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यते नार्चितस्त्वं दादुश्शापाधिरण्यान् बितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयताः पूर्वपुत्रान् मरीचेये। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिततापसैः समेतः। गच्छन् विमूर्तिरुपयोर्युगपण्णिकेतं एकेन भूरि विभवैर्विहितोपचारः अन्येन दद्धिनभृतैश्च फलौधनाद्यैः तुल्यं प्रसेदितदधात च मुक्तिमाभ्याम्। भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्द्यात् इति कलकथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजति या कुण्ठिताञ्चस्य बुद्धिं तत्त्वारूढां विधातुं परमतमपद प्रेक्षणेनेति मन्ये। नष्टा अष्टास्य पुत्राः पुनरपि तव तु पेक्षया कष्टवाधः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारकामापपार्थः मैत्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यः प्ररोधं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपरुतसुत सन्निवेक्ष्ये कृशूनम्। मानीसत्वां पृष्ट्वा द्विजनिलयगतो पानजालैर्महास्त्रैर्रुद्धा सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं ततान्यात् सुरवरनगरीर्वित्य याः साध्य सद्यो मोघोत्यागः पतिष्यन् उत भुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतत तिमिरभरमतो चक्रधाम्ना निरुन्धन् चक्रांशु क्लिष्टदृष्टिं स्थितमत विजयं पश्येति वारां पारे त्वं प्राददर्शं किमपि हि तमसां दूरदूरं पदं ते तत्रासीनं भुजङ्गा दीपशयनतले दिव्यभूषायुधात्यैरावीतं पीतचेलं प्रतिनवजलधश्यामलं श्रीमदङ्गं मूर्तीनामीशितारं परमिहति सृणा मेकमर्थं श्रुतीनां त्वामे त्वं परात्मन् प्रियसखसहितो नेमितक्षेमरूपम्।
युवा मामे बद्ध्वा बधिकविवृतान् तर्हि तत्तया विभिन्नौ सन्द्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं त्रारेघेदान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादा प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रबध्नन् ईजानो यज्ञभेदैरतुलविहृतिभिः प्रीणयन्नेन नेत्राः भूभारक्षे पदम्भात् पदकमलजुषा मोक्षणा यावतीर्न पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजता रूषितस्त्वं यलासि प्रायेण द्वारवत्याम् आवृतदयितधा नारदस्त्वद्रसार्द्रस् तस्माल्लेभे कदाचित् खलु सुकृतनिधेः स्वत्पिता तत्त्वबोधं भक्तानामग्रयायी स च खलु मतिमा नुद्धवस्त्वत्तयेभ प्राप्तो विज्ञानसारं सकिल जनिहिता यादुनास्ते पदर्व्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुस् सर्वतः सर्वलोकात् सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।